शनैश्चरकवचम् अस्य श्रीशनैश्चरकवचमन्त्रस्य कश्यपऋषिः अनुष्टुप्छन्दः रविपुत्रो मन्दगतिर्देवता शं बीजम् नं शक्तिः मं कीलकम् शनैश्चरप्रीत्यर्थे कवचजपे विनियोगः शनैश्चराय अङ्गुष्टाभ्याम् नमः मन्दगतये तर्जनीभ्याम् नमः अधोक्षजाय मध्यमाभ्याम् नमः सौरये अनामिकाभ्याम् नमः शुष्कोदराय कनिष्ठिकाभ्याम् नमः छायात्मजाय करतलकरपृष्ठाभ्याम् नमः शनैश्चराय हृदयाय नमः मन्दगतये शिरसे स्वाहा अधोक्षजाय शिखायै वषट् सौरये कवचाय हुम् शुष्कोदराय नेत्रत्रयाय वौषट् छायात्मजाय अस्त्राय फट् भूर्भुवः सुवरोम् इति दिग्बन्धः ध्यानम् कृष्णाम्बरधरम् देवम् द्विभुजम् गृध्रसंस्थितम् सर्वपीडाहरम् नृणाम् ध्यायेद्ग्रहगणोत्तमम् शृणुत्वम् मुनयः सर्वे शनिपीडाहरम् शुभम् कवचम् ग्रहराजस्य शौरेरितमनुत्तमम् कवचम् देवतावासः कवचम् वज्रपञ्जरम् सर्वपीडाहरम् श्रीमत्सर्वसौभाग्यदायकम् शिरः शनैश्चरः पातु पालम् वै सूर्यनन्दनः नेत्रे छायासुतः पातु श्रोत्रे पातु यमस्तथा नासाम् वैवस्वतः पातु मुखम् मे भास्करस्तथा शुष्ककण्ठस्तु मे कण्ठम् बाहू बभ्रुस्तथैव च हृदयम् पिङ्गलः पातु कोणस्तः पार्श्वयोर्युगम् नाभिम् नीलाञ्जनः पातु कटिम् रौद्रस्तथैव च ऊरो ममान्तकः पातु यमो जानुयुगम् तथा पादो मन्दगतिः पातु सर्वाङ्गम् पातु पिप्पलः